आवाज नहीं जा रही मेरी? मम ध्वनि श्रूयते? दिवाकर महाभाग, दिवाकर जी। प्रणम्यन्तु। नारायण, मम ध्वनि आयाति? प्रणम्यन्तु स्वामी। वाणी श्रूयते? हाँ भवताम् अपि श्रूयते श्रूयते। ये अन्ये जनाः न आगच्छन्ति किं? तेषां कृते लिङ्क् इति नामधेय प्रेष्यताम्। न जानामि किमर्थं न सूच्यतां कदाचित् तेषां पार्श्वे सम्पर्क सूत्रं न भविष्यति। किमपि नूतनम् आयोजितम्। जी स्वामी। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान्त्यष्टचतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनीमन्त्रराजसहितं वन्दे गुरोर्मण्डलम्। तो यह अस्माभिः सदाशिवादीनाम् ईशान वामदेव सद्योजात अघोर तत्पुरुष अघोर इत्येते पंचब्रह्म परत्वम् अधीतमासीत्। पश्चात् काष्ठ वह्नि तण्डुलादि संयोगे नैव पाकः संभवति, येषाम् अभेदेन पाकः संभवति और पार्थक्ये न भवति इति अनेन सिद्धान्तिना यत् अभेदः स्थापितम् तस्य शास्त्रार्थः चलति स्म। अत्र वादी स्वस्वरूपा स्थितिः कापि पूर्णैव विजृम्भते, ननु वस्त्येव क्रिया यस्यां भेदः प्रत्यवभासते सैवं क्रिया भेदं प्रत्युत प्राग्व्यपोहति। तथा हि भेदभूमौ ये काष्ठज्वलनतण्डुलाः तैव पाकाविष्ठत्वे भेदं प्रोज्झन्ति सादरम्। यद्भिन्नस्वरूपास्ते पाक्यैक्यं तत् कथं भवेत्? तो एतेषामपि भिन्नत्वे सति पाकैक्यम् अर्थात् पाकक्रिया न संभवति। ज्वलनक्लेददाहादि तत्पाक इति शब्यते। किं नाम पाक इति विप्सायां? पाकः किं भवति? ज्वलनं क्लेदनं। क्लेदनं तत्र क्लित्तिः नाम यत् तण्डुलकणानां यत् मार्दवं भवति मृदुभावः, क्लित्तिः दाहः, एतेषां त्रिसॄणां माहत्य पाक इति नाम भवति। तो पाकित्युच्यते नान्या क्रिया नामास्ति किंचन काचन। एतदेव कथं भव्यः एकं फलम बाह्यः एवं एकं फलमभीसितं कथं सम्पादयेयुस्ताः पूर्वोक्ता एव हेतुतः ननु लोचन दीपार्थ मनस्कारः। मनस्कारः अत्र पाठान्तरूहे रवस्कारः इति अपि लिखितं, शब्दनम् इत्यादि। तत् यः अस्माभिः अधीतम् इव। जी। तो अत्र ईश्वरस्यापि स्वतन्त्र्यं कर्तृतां विदुः। तत् कुम्भकार दृष्टान्ते यत् कुम्भकारस्य स्वातन्त्र्येण तत्र नास्ति किं निमित्तत्वं। कथं नास्ति तत्र मन्ये कुम्भकारस्य प्रतिभुवः अधमर्ण्यादिवत् अत्र कर्तृत्वं भवति कुम्भकारादीनां। वस्तुतः कर्तृत्वं तु परमेश्वरस्य एव। सर्वकर्तृत्वं परमेश्वरस्य एव भवति। नहि सोऽस्त्यंशलेषोऽपि सर्वकर्तरीयं प्रति न कमंशं कुम्भकारादैः प्राप्तुं भवतु हेतुता स्वयस्य स्वय समवायात् कारणांशे प्रवृत्ति न हि ज्ञाने इच्छा यतनमस्ति कर्तृत्वं नानदित्यपि तस्माद् नान्यस्य कर्तृत्वं कदाचित् अपि संभवेत्। अन्यस्य ईश्वर व्यतिरिक्तस्य
तस्यापि कर्तृत्वं कदानीमपि न संभवेत्। ईश्वराद् ईश्वरस्यापि स्वातन्त्र्यं कर्तृतां विदुः। यत् वैयाकरणेषु यत् शाब्दिकाः स्वतन्त्रः कर्ता इति प्रोक्तं, तत्र ईश्वरे स्वातन्त्र्यम् ईश्वरे एव भवति, अतएव कर्तृत्वम् ईश्वरस्यैव। तदित्थं परमेशानां भेदे वात्मनां प्रभवन्ति न कर्माणि बन्धनाय स्वभावतः। अस्यापि यः विवेचनं जातम्। तथा हि प्रथमम् ईशान तत्पुरुष सद्यो जातैरेकैकस्य उद्बुभूषुभिः सद्भिर्भेदत्रयम् उल्लासितम् उद्भूतैश्च इति एकैके भेदाः षड्भिः त्रिरप्येभिः संभूयोल्लासित एको भेदः ईश तत्पुरुषौ ईश सद्योजातौ सद्योजात तत्पुरुषौ इति द्व्यात्मना संभूयापि एभिः त्रिभिर्भेदत्रयम् समुल्लासितम् ईश तत्पुरुष जातैरुद्भूतैरुद्बुभूषुभिः एककैः षड्भिरेकेन त्रिकेण द्व्यात्मकैस्त्रिभिः जायते शिवभेदानां दशानां विविधा स्थितिः। अत्र तन्त्रसारे यत् श्रोतांसि इत्यस्य मीमांसावसरे पंचदश और वस्वष्टकम् इति लिखितं। अत्र दश इत्येतेषां व्याख्या भिन्नतया क्रियते मालिनी विजयवार्तिके। तथापि स्वयमेतादृग्देवो मानविवर्जितः निजस्वातन्त्र्ययोगेन कृत्वात्मानं चराचरं कथं करोति। प्रथमम् ईशान तत्पुरुष सद्योजात इति एकैकस्य उद्बुभूषुभिः पंचदः भवति, सद्भिः भेदत्रयम् उल्लासितं। तदनन्तरम् उद्भूतश्च इति एकैकभेदाः षड्भिः अप्येभिः संभूय उल्लासित एको भेदः। तो एवं तत्पुरुष ईशौ ईश सद्योजातौ सद्योजात तत्पुरुषौ और अपरः द्व्यात्मना एभिः भेदत्रयं समुल्लासितम् ईश तत्पुरुष जातैरुद्बुभूषुभिः एकैकैः षड्भिरेकेन त्रिकेण नाध्यात्मा इति द्व्यात्मकैस्त्रिभिः जायते शिवभेदानां शशिभेदानाम् इति पाठः दशानां विविधा स्थितिः। दशानां वा दशानां जागृतादि दशानां विविधा स्थितिः जायते। अतएव विचित्राभ्यासं विधिभ्यो मिश्रतावशात् चित्राण्यत्र शिवाख्येऽपि भेदज्ञानानि तेनिरे तदा यदा त्रयाणां वक्त्राणां वामदक्षिणसंगतिः तदा प्रत्येकशक्तित्वम् उद्भविष्यद् भवदुद्भवैः षण्णां त्रित्वे रुद्रभेदस्ते अष्टादश धा स्थिता। दश प्रकाराः तदनन्तरम् अष्टादश प्रकाराः। प्रत्येक शक्तित्वं भविष्यत् एकः भविष्यद् भवत् उद्भवैः अग्रे यत् उद्भवैः उद्भूतं भविष्यत् इदानीं यद् भवति अग्रे भविष्यति। एवं एकैकस्य षण्णां त्रित्वे अष्टादश प्रकाराः भवन्ति। एकैकं पञ्चवक्त्रं दशाष्टादशेति पाठः। एकैकं पञ्चवक्त्रं दश अष्टादश इति पाठः। एकैक पञ्चवक्त्रं दश अष्टादश दशाष्टादश भिन्नस्य ततो भेदैर संख्यता पूर्वोदितैः पूर्वोदित यथा स्वस्वज्ञानकर्म विचित्रिता निर्णीयन्ते यतस्तेषु। ये मालिनी विजयवार्तिकं वर्तते। दिवाकर जी, मालिनी विजयवार्तिकं भवतां पुरतः अस्ति न वा? सहनमयं न कर्तुं शक्यते। जी ये ग्रन्थः पीडीएफ मध्ये तु अस्ति, अच्छा। परन्तु तस्य प्रचालनं सम्यक् रूपेण न जानामि। अच्छा, न भवति, भवतु नाम।
तो एतेषाम् अन्यान्य एव बोधो हि समाच निर्णीय पूर्वोदिताः तथा स्वस्वज्ञानकर्म विचित्रिताः निर्णीयन्ते यतस्तेषु तेन न पुनरुक्तता। दश अष्टादश भिन्नस्य ततो भेदैरसंख्यता। दशविधाः पंचवक्त्राणि दशः अष्टादश भिन्नः ततः येषां भेदानाम् अवान्तरभेदानाम् असंख्याकाः अवान्तरभेदा भवन्ति। पुरोदित पथा यथा स्वस्वज्ञानकर्म विचित्रिताः निर्णीयन्ते यतस्तेषु तेन न पुनरुक्तता। तो यथा स्वस्वज्ञान कर्म विचित्र ज्ञान कर्म वैचित्रेण यथा एतेषां निर्णयः जातः अत्र यत् पूर्वोदित यथा स्वस्वज्ञानकर्म तत्र ज्ञानकर्म वैचित्रेण यतो हि निर्णीताः अतः पुनः अस्य उल्लेखे कृते सति पुनरुक्ति दोषः न आयाति। अन्यान्य एव बोधो हि समाचार क्रियाक्रमः तत्र तत्र तथा प्रोक्तः सर्वस्तु शिवधामगः। यथा जलकणाः सर्वे विश्राम्यन्ति महाम्बुधौ तथा ज्ञानक्रिया सर्वे संवित सिन्धौ महेश्वरे। मितमपि जलभूमौ सूर्यांशुभिः किल पीयते तदपि च पुनर्वृष्टिर्द्वारे प्रयाति महर्णवम् जगति निखिलं ज्ञानं कर्मस्फुटं किमपि स्वयं किमपि च परैः पारं पर्यात् शिवारणसि मज्जति। तो मितमपि जलं भूमौ सूर्यांशुभिः किल यदि स्वल्पं जलं भूमौ निक्षिप्तं स्यात् तत्क्षणात् शुष्कं भवति सूर्यरश्मिभिः तत् पीयते तदपि च पुनर्वृष्टिद्वारे प्रयाति महारणमं तच्च सूर्यांशुभिः यत् स्वल्पमपि जलं यत् पीयते तद् वृष्टिद्वारेण समुद्रं गच्छति। जगति निखिलं ज्ञानं कर्म स्फुटं किमपि स्वयं जगति यद् ज्ञान कर्म इत्यादिकं स्वल्पं स्वल्पं यद् भवति तत् सूर्यरश्मिभिः शिवरश्मिभिः तत् पीयते किमपि च परैः परं पर्यात् शिवारणसि मज्जति तच्च शिवे निमज्जति अर्थात् लौकिकम् अपि यत् किंचित् ज्ञातृत्वं किंचित् कर्तृत्वम् इत्यादि यद् भवति तच्च परंपरया शिवे सर्वज्ञे सर्वकर्तरि शिवे एव पर्यवसीयते। यच्चान्ते दक्षिणे हार्दं लिंगम हृत परमं पदं तदप्यन्तकृताशेष सृष्टभावा भावसुनिर्भरम्। दक्षिणे यत् हार्दं लिंगम भवति हृत परमं हृत तत् तदप्यन्तःकृताशेष सृष्टभावसु तस्मिन् संपूर्ण सृष्टभावं तस्मिन् निगृहीतं भवति तस्मिन् अंतर्भूतं भवति। भेदभावकम् आयीय तेजोंशग्रसनात् तत् सर्वसंहारकत्वेन कृष्णं तिमिररूपधृक्। तो अत्र पंचवक्त्राणाम् और ये तिमिरादि रूपम यद् भवति भेदभावम् आयीय तेजस्य अंशग्रसनात् तत्र सर्वसंहारकत्वात् कृष्णं तिमिररूपधृक् तमः प्रधानत्वात् तिमिररूपं भवति। विज्ञानशास्त्रे कथितं मत एव महेशिना लीनं मूर्ध्नि वियत् सर्वम् इत्यादि तिमिरं विभोः एवमेव दुर्निशायां कृष्णपक्षागमे चिरं भावयेद भैरवं रूपं भावयद्भिर्दुराविधम्। विज्ञानशास्त्रे विज्ञानभैरवे प्रोक्तं यत् लीनं मूर्ध्नि वियत् सर्वं मूर्ध्नि स्थाने अस्य ध्यानं भवति मूर्ध्नि सहस्रार्यात् उपरि द्वादशान्ते सर्वं लीनं विभावयेत् एवं ध्यानं कुर्यात् यत् मम सहस्रारचक्रात् द्व्यङ्गुलम् उपरि तत्सर्वं चराचरं लीनं भवति परमाकाशे एवं वियत् सर्वम् इत्यादि तिमिरं तदनन्तरं तैमिरं भवति सर्वत्र। एवमेव दुर्निशायां कृष्णपक्षागमे चिरं दुर्निशात् अमावास्यायां कृष्णपक्षस्य आगमे यत् सर्वं यत्र कृष्णे तैमिरे सर्वं प्रविलीयते तद् भैरवं रूपं भावयद्भिः दुराविधम् उक्तं च यत्र स्वर दुःखं तमो वा द्वय संवृते न विद्या कर्म संबंधः पारतंत्र्यादि दर्शनात्। तत्र एवं विधः उपासीनस्य एवं यः उपायम् आसादयति तस्य
तत्र दुर्निशायां तस्य दुःखं द्वैतस्य संवृतं भवति, संकोचः भवति, तम स्वरदुःखं तत्र न भवति, अविद्या कामकर्मणा सम्बन्धः न भवति, तत्र पारतन्त्र्यादि दर्शनात् यत् अविद्या कामकर्मणां कर्मणा अविद्या कामकर्म सम्बन्धः यद् भवति तच्च न भवति। एवं ध्यातुः। तदत्र तिमिराकारे भैरवीये वपुष्यलम् अंतरलीनतया भाति यावद्वक्त चतुष्टयम्। तो अंतरलीनतया ये अस्य मूर्धनि द्वादशान्ते यत् वियत् मूर्धनि वियत् वियति सर्वं लीनं विभावयेत् एवं भावनया किं भवति यावद्वक्त्र चतुष्टयं चतुर्णां वक्त्राणां तस्य अभ्यन्तर तस्मिन् अंतरलीनतया भैरव वपुषि तिमिराकारे भैरवीय वपुषि तस्य लयः भवति। यावद्वक्त्र चतुष्टयम् उद्बुभूषुः तथोद्भूतं रोधितसु तिरोहितम् इत्थं युगपदैवैतद् भेदा षोडशात्मकम्। तो एवं वक्त्र चतुष्टयम् ये मूर्धनि वियत् वक्त्रं भवति ईशानः, अन्येषां चतुर्णां वक्त्राणां वक्त्रसु किं भवति तिरोधितसु तिरोहितम् उद्भूतम्। एवं त्रिधा दशा भवति। उद्बुभूषुः उद्भूतं तिरोधित्सु तिरोहितं चत्वारि अवस्था भवति। चतुर्णाम् अवस्थानां चतुर्णां वक्त्राणां वक्त्रचतुष्टयस्य संयोगेन षोडशात्मकं भगवान् भैरवः सिद्ध्यति। दक्षे वैसर्गिके हार्दे स्वतंत्रे च शिवे विशत् अष्टाष्टकात्मकं शास्त्रम युगपद भैरवात् इदम्। तो दक्षे वैसर्गिके ये वैसर्गिके हार्दे स्वतंत्रे च शिवे विशत् एवं षोडशात्मकं दक्षे वैसर्गिके हार्दे यस्मिन् हृदयं भवति स्वतंत्रे च एवं विधे शिवे विशत् अष्टाष्टकात्मकं शास्त्रं युगपद भैरवाविदम्। अष्टाष्टात्मकं यद् भवति चतुष्षष्ट्यात्मकम् अष्टाष्टकं भवति अष्टाष्टकं भवति चतुष्षष्टि चतुष्षष्ट्यात्मकं शास्त्रं युगपद भैरवाविदम्। तो एतेषां भैरवशास्त्रम् अष्टाष्टकं भवति। ये तंत्रसारे अधीतम् अस्माभिः। पंच स्रोतांसि पंचस्रोतः पंचदश वसुवष्टक पंचदश वसुवष्टक इति रीत्या चतुष्षष्टि भवन्ति। इत्थं तंत्रं रुद्रशिव भैरवाख्यं स्थितं त्रिधा वस्तुतो हि त्रिधैवेयं ज्ञानसत्ता विजृम्भते। तो एवं अनेन प्रकारेण रौद्रम शिवम शैवम और भैरवम त्रिविधम तंत्रम स्थितम। रौद्रे प्रायशः शिवस्य नानात्वं जीवानां नानात्वं शिवस्य नानात्वं एवं विधाः बहुविधः भेदः विमृश्यते रौद्रे तंत्रे। शिवे भवति किंचित् भेदपरः जीवशिव परमशिव भेदपूर्वकं शैवतंत्रेषु भवति। भैरवे भवति स्वात्मा भेदेन। अहमर्थिता यस्मिन् किम् अस्माभिः इदानीं किं पठ्यते श्रीकण्ठभाष्यम् ओम नमो अहमर्थाय। ओम नमो अहमर्थाय लोकानां सिद्धे हेतवे तद्भवति भैरवे तंत्रे। अत्र यद्यपि पाशुपतं विधि लिखितं तथापि तद् भैरवं भैरवे अहमर्थरीत्या शिवः विमृश्यते। वस्तुतो हि त्रिधैवेयं ज्ञानसत्ता विजृम्भते। ये भगवतः यदि पूर्णस्य सर्वज्ञस्य परमेश्वरस्य या ज्ञानसत्ता भवति सा एव ज्ञानसत्ता रुद्रशिव भैरव इति त्रिविध प्रकारेण विजृम्भते। विजृम्भते प्रसरति। भेदेन भेदाभेदेन तथा च भेदसन्धिना तथा च मुख्या शाम्भव्यः त्रिस्र इच्छादि शक्तयः। एकः भेदेन
भेदेन कः रुद्रः, अभेदेन कः भैरवः, भेदाभेदेन इति शिवः। एवं त्रिविधः तथा च मुख्या शाम्भव्यः त्रिस्र इच्छादि शक्त्यका। तथा एवं मुख्या या शाम्भव्याः शक्तयः ज्ञानेच्छा क्रिया इति त्रिविधा शम्भुसम्बन्धिन्याः शक्तयः भवन्ति। तत्रैव तु प्रपञ्चेन पञ्चशक्त्यादि योजनं। तत्रैव ये प्रपञ्चेन विस्तारादिक्रमः यथा पूर्वं प्रोक्तम्, उद्भूत उद्भविष्यत् उद्भविता उद्भूतम् इत्यादि चतुश्चतुः कृत्वा पंचशक्त्यादि योजनं भवति। इत्थं मध्ये विभिन्नं तत्त्रिकमेव परं तथा शास्त्रमस्मद्गुरुगृहे संप्रदायक्रमात् स्थितम्। अत एव हि नैकट्याद् वामदक्षिणशास्त्रयोः धारा प्रान्तधरा प्रान्ते कौलिकी प्रविजृम्भते। ततोपि संग्रदाशेष भावोपाधिषु निर्भराः भैरवः परमार्थोद्यत रव ब्रह्मित वृत्तिका शक्तिका इति पाठः। ये अस्य स्ववृत्तान्तेऽपि सर्वान्ते लिखति अभिनव गुप्ताचार्यः। तेन बहवः गुरवः आसादिताः, किन्तु केनापि रौद्र पाशुपत नाकुलीशाः केनापि स्वात्मा भेदेन किं तत्त्वम् इति वर्णद्वयी न येषां जिह्वाग्रं पस्पर्श इति लिखति अभिनव गुप्ताचार्यः। तो सर्वान्ते अर्धत्रयम्बकमठिकायां भैरवतन्त्रे तस्य दीक्षा अभूत्। भैरवतन्त्रे भवति यतो अस्माभिः प्रपञ्चोपशमं शान्तं शिवम् अद्वैतं यच्चतुर्धं मन्यन्ते स आत्मा स विज्ञेयः। स्वात्मा भेदेन शिवः तुरीयः स्वात्मा भेदेन अभ्युपगम्यते, तद्वत् तस्मिन् सर्वान्ते दीक्षा अभूत्। तो तस्यैव भैरवः परमार्थोद्यत धारा प्रांत धरा प्रांते कौलिकी प्रविजृंभते। ये धारा प्रांत क्वचित भवति। शास्त्रम अस्मद् गुरुगृहे संप्रदाय क्रमास्थितम्। ये भैरव शास्त्रम अस्मद् गुरुगृहे अस्य एका अत्र गुरुः शंभुनाथ इत्यस्य एका गुरुः आसीत्। शंभुनाथः एका गुरु आसीत्, तेन असौ भैरवे तंत्रे दीक्षितः। किन्तु इदानीम् अस्मद् गुरुगृहे मन्ये उत्पलदेवाचार्यस्य गृहे संप्रदाय स्थितम्। अत एव नैकट्याद् वामदक्षिणशास्त्रयोः धराः प्रान्तधरा प्रान्ते कौलिकी विजृम्भते। यत्र वामदक्षिणयोः यत्र स्थितिर्न भवति, यद्वा वामदक्षिणशास्त्रयोः नैकट्यात् सन्निकर्षात् सन्निहितः या धारा वर्तते, तत्र प्रान्तधारायाः प्रान्ते सन्निकटे कौलिकी धारा विजृम्भते। ततोपि संग्रता शेष भावोपाधिषु निर्भरः। कौलिकी या धारा भवति, तस्याः धारायाः अपि अग्रे ततोपि अग्रे गत्वा भैरवः परमार्थ उद्यत रव ब्रह्मित वृत्तिकः। तत्र रवः भवति यथा अत्र अस्माभिः अधीतं निरपेक्षो रवः श्रुतिः, वेदः श्रुतिः निरपेक्षरवः इति भवति। तत्र भैरवः इत्यत्र भरणरमण वमनम् इति त्रिशिका इत्यादिषु अधीतं, किन्तु रवः अत्र परमार्थोद्यत रवः। परमार्थोद्यत नाम केनापि ये कर्णयो अंगुलिं दत्वा न श्रूयते, परमार्थतः स्वरसतोऽपि रवति नदति। तादृशः यः रवः तेन ब्रह्मित वृत्तिकः, तेन तस्य वृत्तिः उपबृंहिताः विकसिताः। यत् भैरवः संप्रदायः वर्तते, ईशान वामदक्षासु तासु शक्तित्रयं क्रिया। ईशान ऊर्ध्ववक्त्रं, तस्य वामे दक्षिणे ज्ञानेच्छा क्रियादीनां क्रमात् ईशान वामदक्षासु तासु शक्तित्रयं क्रमात् परादिशक्तित्रयं क्रोडीकृत्य अवतिष्ठति। अत्र परादिशक्ति इत्यनेन परा चित्परा परात्परा इति तिसॄणाम् अपि ऊहः सुसंगतं भवति। क्रोडीकृत्य अवतिष्ठते तद्विभावयति भेदविभागं तत्स्फुटत्वकृतोक्तमनन्तं संग्रसिष्णु परमेश्वर रूपं वस्तु तस्त्रिशिरय्येव निराहु।
यदि त्रिशरो भैरवः यत् भवति, पौराणिकेषु एकः त्रिशिरा नाम राक्षसः आसीत्। राक्षसः न आसीत्, स तु अन्वयात् राक्षसः अपि और देवः अपि मनुष्यः अपि। तस्य पुराणे वर्तते कथा। रामसलाई ये किं सन्ति, दिवाकर जी, कृष्णन जी सन्ति। प्रणमामि प्रणमामि। ये भवतां तत्र त्रिशिरापल्ली इति नामधेयः कश्चित् स्थानं वर्तते केरलेषु। तिरुचिरापल्ली वर्तते तत्र त्रिचिरा इति, तत्र शिरः इत्यस्य द्रविडपभ्रंशे त्रिचिरा इति रूपं जातम्। अन्यस्य त्रिशिरः भवति। त्रिशिरः भवति। ये त्रिशिरा नाम कश्चित् ये ऋषिः आसीत्। ऋषिः आसीत्। एकेन वक्त्रेण सोमं पिबति स्म, द्वितीयेन दुग्धं, तृतीयेन मैरेयं, वारुणीं पिबति। तो अनेन तस्य त्रिमुण्ड त्रिशिरः इति नाम। तो वस्तुतः त्रिशिरा नाम कश्चित् ये न भवति, तस्य अध्यात्म दृष्ट्या त्रिशिरः न भवति। परादिशक्तित्रयं क्रोडीकृत्यावतिष्ठते तद विभावयति भेद विभागम। परादिशक्ति परा पश्यन्ति, मध्यमा इति त्रीन् यद्वा परा चित्परा परात्परा त्रितयं शक्तित्रयं क्रोडीकृत्या यदवतिष्ठते तद विभावयति भेदेन भेद भेद विभागः विभाव्यते, भेदः विभाव्यते। तत्तत् तत्स्फुटत्वकृत अथोक्तमनन्तं तस्य स्फुटत्वकृत तदनन्तरं यत् तस्य तेन यत् अनन्तस्य यत् किं भवति, बोधः भवति, संग्रसिष्णु परमेश्वर रूपं। तत् अनंत परमेश्वरस्य अनंतं संग्रसिष्णु, यत् परमेश्वरः ग्रसितुम् इच्छा, ग्रसिष्णा अथवा किम् इष्णुच् खिष्णु कः प्रत्ययः वर्तते, सम्यक् प्रविलापयितुं। कवलम् अस्य अलङ्ग्रास इति नाम भवति क्रमशास्त्रे। अलङ्ग्रास हठपाक तत् सम्पूर्णं यत्किमपि स्फुटत्वकृत अथोक्तम् अनन्तं संग्रसिष्णुः यत् परमेश्वर रूपं भवति, वस्तुतः तस्यैव त्रिशिर इति नाम। परमेश्वर एव परादिशक्तित्रयं क्रोडीकृत्य अवतिष्ठते और तद भेद विभाग प्रसक्तं यत्किमपि वर्तते विकल्प जातं तं सर्वं ग्रसितुं, तत्सर्वं ग्रसितुं यत् भगवतः परमेश्वरस्य रूपं भवति तस्य नाम त्रिशिरः। अत्र शैवागमेषु शिवव्यतिरिक्तं शिव एव तत्तत् रूपाणि विभरति। स्वयं एतेषां त्रिशिरा नाम कश्चित् तत् मातृकाचक्र विवेके अस्माभिः अधीतं। बलभित् नाम कश्चित् बल नाम कश्चित् राक्षसः नास्ति। तस्य भेदनं वकार लकार स्वादिष्ठान चक्रे भवति। बम भम मम यम रम लम, बम भम मम यम रंग लंग इति यत् षट्चक्रं भवति, तस्य भेदनं यत् करोति स एव बलभित्। तद्वदिहापि त्रिशरः नाम कश्चित् राक्षसः यद्वा कश्चित् ऋषिः नास्ति, स परमेश्वर एव सम्पूर्णं विश्वविकल्पं, त्रिविधं विश्वविकल्पं ग्रसिष्णुः यत् ज्ञानेच्छा क्रिया अत्र परात्परा चित्परा इति शक्ति शबलितः भवति, तस्यैव नाम त्रिशिरा। ऊर्ध्ववाम तदन्यानि तंत्राणि च कुलानि च रूढाभ्यमुभ्यधारायां रूढाभिः अत्र कश्चित् पाठभेदः तु नास्ति। उभयधारायां भेदसंकोचहानये परप्रकाश विषयस्त्रिकार्थस्त्रैधया स्थितः स एष परमेशेन ज्ञानचन्द्राख्ययोदितः स एष सर्वशास्त्रार्थः परवाग्वृत्तिसंश्रितः अनुल्लसित तदवाच्य वाचकादि विभक्तितः पश्चात्तु ज्ञानशक्त्यंश प्राधान्य स्फुरितात्मनि क्रियाशक्ति सुसूक्ष्मायां सादाख्यैश्वर्य संपदि पश्यन्ति मध्यमा धाम्नि संजल्पोल्लेखयोगतः पदवाक्यस्वरूपेण वर्तते
वर्णरूपिणा। तो एवं ऊर्ध्वं भवति शास्त्रम् ऊर्ध्व वाम अन्ये शास्त्राणां तत्तत् वक्त्रसम्बन्धात् संप्रदायक्रमात् ऊर्ध्व वाम तदन्यानि तंत्राणि ऊर्ध्वमुखात् यानि तंत्राणि निर्गतानि ऊर्ध्वतंत्राणि वामात् वामतंत्राणि एवं ऊर्ध्व वाम और अधः शास्त्राणां और कुलानां रूढ़ाभ्याम धारायां तस्मिन् एषु धारायां भेदसंकोचहानये प्रविगालनाय ये परप्रकाश विषय त्रिकार्थस्त्रैधया स्थितः। त्रिकार्थः परप्रकाश विषयः। अत्र परप्रकाशः नाम परमप्रकाशः। परमप्रकाश विषयः यस्य सत्रिकार्थः त्रिप्रकारेण त्रिरूपेण अवस्थितः इत्येव। इदानीं त्रिशिरः परमेश्वरः त्रिशिरः कथम् इत्यस्य उपब्रह्मणं क्रियते। स एष परमेशेन ज्ञानचन्द्राख्यया उदितः स एष सर्वः शास्त्रार्थः परावृत्ति संस्थितः। स एव परमेशेन ज्ञानचन्द्राख्येन परमेश्वरेण चन्द्राख्यया उदितः यत् सर्वशास्त्रार्थः तत् परावाग्वृत्ति संस्थितः। परायां परावाची वाची तत्सर्वं संस्थितम्। अनुल्लसित तद्वाच्य वाचकादि विभक्तिकः पश्चात्तु ज्ञानशक्त्यंश प्रधान स्फुरितात्मनि तदनन्तरं तस्मिन्नेव परावाचि यदानीं वाच्यवाचक संबंधः वाच्यवाचक भेदः किंचित् स्फुटं भवति तदनन्तरं ज्ञानशक्त्यंश प्राधान्य स्फुरितात्मनि क्रियाशक्ति सुसूक्ष्मायां सादाख्य ऐश्वर्य संपदि। तत्र सादाख्य ऐश्वर्यं सदाशिव एव ऐश्वर्यं भवति इति उक्तम्। वस्तुतस्तु सादाख्य ऐश्वर्य संपदि ये किंचित बहिर्मुखे ईश्वर तत्वे भवति। सादाख्य ऐश्वर्य संपदि पृथक पृथक सादाख्ये और ऐश्वर्य ईश्वर तत्वे पश्यन्ति मध्यमा धामनि संजल्पोल्लेख योगतः। ऐश्वर्ये सादाख्ये और मध्यमायां मध्यमा धामनि पश्यन्ति मध्यमा धामनि संजल्प उल्लेख योगतः। मध्यमायां पश्यन्त्यां मध्यमा धामनि संजल्पः और पश्यन्त्याम् उल्लेखः पदवाक्यस्वरूपेण वर्तते वर्णरूपिणा। वर्तरूपिणा पदवाक्यस्वरूपेण ये सादाख्य ऐश्वर्य संपदि कः वर्तते स एव परम ज्ञानचन्द्राख्यः परमेश्वरः। स्वच्छंद शास्त्रे तेन उक्तं स्वयं देवः सदाशिवः पूर्वोत्तरपदैर्वाक्ये तंत्रं योजितवान् इति। स्वच्छंद शास्त्रे प्रोक्तं गुरुशिष्य पदे स्थित्वा स्वयमेव सदाशिवः पूर्वोत्तरपदैर्वाक्यैः तंत्रं समवतारयत्। स्वच्छंद शास्त्रे तेन उक्तम् अनेनैव कारणेन यतो हि परमेश्वर एव वाच्यवाचक भेदेन और परादि उल्लेख किं वर्तते संजल्पेन और उल्लेख योगित। अत्र लिखितं यद् भवति तत्र तंत्रशास्त्रे लिखितस्य लिपेरपि वैखर्याम् अंतर्भावः भवति। क्वचित् पश्यन्त्याम् अंतर्भावः मन्यते। पदवाक्यस्वरूपेण वर्तते वर्णरूपिणा वर्णरूपिणा वर्णः अकचट तप यशादि। स्वच्छंद शास्त्रे तेन उक्तं स्वयं सदाशिवेन प्रोक्तं यत् गुरुशिष्यपदे स्थित्वा स्वयमेव सदाशिवः तंत्रं योजितवान्। तत्र स्वच्छंदे तु तंत्रं समवतारयत् इति लिखितम्। अत्र तंत्रं योजितवान् इति अत्र केवलम् अर्थमात्रं दीयते। तथा च तत्रैव उक्तं सत्सु तत् सुशिवा वर्णे ध्वनिः। सुशिवा वर्णं पूर्वं तत्र ज्ञेयः सदाशिवः। तत् सुशिवा वर्णे अध्वनि शिवस्य आवरणाध्वनि। तो शिवस्य आवरणम् अत्र सदाशिवः ज्ञेयः। सदाशिवः भवति किंचित् अत्र मलदृशापि भवति। ये मलानां व्यवस्था
महाकाल संहितायाम् एवं भवति। आणवं ब्रह्मणः आणवं प्रोक्तं, विष्णोस्तु मायेयं स्मृतं, कार्मणं मलं रुद्रस्य, ऐश्वर्यम् ईश्वरे स्थितं, सदाशिवे अहंकारः, परशंभो न किंचन। परशंभुः निर्मलं भवति, तो तस्मिन् किंचित् अहंकारस्य संयोगे जात सति सदाशिवः भवति, परमेश्वरः। तो सुशिवावरणं, सुशिवः अत्र परमेश्वरः, परमेश्वरस्य आवरणं पूर्वं तत्र सदाशिवः भवति। शिवदशकसंयुक्तो एवं ज्ञेयः सदाशिवः। सुशिवावरणे अध्वनि सुशिवावरणं पूर्वं तत्र ज्ञेयः सदाशिवः। सदाशिवः शिव एव, परमशिव एव किंचित अहंकारादिकम् आसाद्य यद्वा किंचित मलम् आसाद्य सदाशिव पदवीं प्राप्नोत्, सदाशिव पदवीम् आसादयत्। शिवदशक संयुक्तो रुद्राष्ट दशकान्वितः, अधिकारो हीश तत्त्वे तज्जिगीषातु सौशिवे। शिवदशक संयुक्तो रुद्राष्टक दशान्वित, रुद्रा अष्टादशकान्विता, उपरि दश शिवः और रुद्राणाम् अष्टादश यत् प्रोक्तम्। अधिकारो हीश तत्त्वे तद् जिगृक्षातु सौशिवे। तस्य ईशतत्वे, ईश्वरत्वे तस्य अधिकारः भवति और तस्य जिगृक्षा आदातुम् इच्छा शिवे भवति। सौशिवे सुशिवे सदाशिवे वा। वर्णे बिंदुतो भोगनाम्नि विभव नारायण मोहन आयाते आयाति स्वामी जी। दिवाकरम आवागा। अच्छा, आयाति तो स्वामी जी, सर्वगोचरमायी ये श्रुति वैखरी उपाश्रिताः वर्णवाक्य पदात्मानः शास्त्रार्थाः लोकगोचराः। अत्र पुरायतनेन प्रतिज्ञातं प्रतिज्ञापितं परायां
स एष सर्वः शास्त्रार्थः परावाग्वृत्तिसंश्रितः। एतावता तस्य व्याख्यानं जातं। कथमभूत् तस्य उपोद्बलकत्वेन अनेन बहु आगमरहस्यम् अत्र उपन्यस्तम्। तथा च तत्रैव प्रोक्तं तदनन्तरमेतासु शिवरुद्राविधास्वलं मायेयाध्वनिकृप्तासु च पुरा शिवपदादधः स्थितिः तस्मादीश्वरोर्ध्वे सदाशिवपदादधः। शिवदशकसंयुक्तः रुद्राष्ट अष्टादशकान्वितः अष्टादश रुद्रान्वितः यः अधिकारः ईश्वरतत्त्वे तज्जिघृक्षातु सौशिवे तस्य ग्रहीतुम् इच्छा सदाशिवतत्त्वे भवति। वर्णो बिंदुतो भोग नामनि विभवतो विभो वर्णे बिंदुतो भोग वर्णे बिंदुतो भोग नामनि विभवतो विभो भैरवाख्यस्य बोधस्य शक्तितत्त्वे परं त्रयम्। तेषां शक्तितत्त्वे पुरा सदाशिवतत्त्वं मीमांसितं। सदाशिवतत्त्वे ईश्वरतत्त्वे ये सदाशिव शिवदशकं रुद्राष्टकम् एतेषाम् अधिकारः भवति। तदनन्तरं त्रिसॄणां भैरवाख्यस्य बोधस्य शक्तितत्त्वे परं त्रिसॄणाम् अधिकारः भवति। त्रयं स्थितिः तस्माद् ईश्वरोर्ध्वे सदाशिवपदादधः। येषाम् अन्तर्वर्ती ईश्वरात् ऊर्ध्वं सदाशिवपदात् अधः सुशिवा वर्णेनोक्ता श्रीमत् स्वच्छन्दशासने। ये पुरा यत् सुशिवावरणं यत् प्रोक्तमासीत् आवरणं शिवस्य यत् आवरणं भवति तत् तस्य स्थितिर्भवति ईश्वरतत्त्वात् ऊर्ध्वम् और सुशिवावरण आवरणं क्व भवति सदाशिवपदात् अधः और ईश्वरपदात् ऊर्ध्वम् इति श्रीमत् स्वच्छन्दसाधने। आगमिकत्वात् तत्र कथं भवति इति न ऊहनीयं, भवति एवं भवति इत्येव ज्ञातव्यम्। तदनन्तरं वेतासु शिवरुद्रभेदास्वलं मायेयाध्वनिकृप्तासु शिवैरुक्तः शिवाविधः भेदो रुद्रैश्च रुद्राख्य इति प्राप्तो विचित्रतां ततः प्रोद्यत्क्रियासार प्रोल्लसात् क्रमशः स्फुटम्। सर्वगोचरं मायेय श्रुतवैखरी उपाश्रिताः वर्णवाक्यपदात्मानः शास्त्रार्थः लोक गोचराः। भेदः तदनन्तरं शिवाभिधः मायीयध्वनि मायीयः मायात्र भवति तस्य किं विद्यायाः अधस्तात्। तदनन्तरमेतासु शिवरुद्रभिधासु वलं मायेयध्वनिकृप्तासु शिवैरुक्तः शिवाविधः भेदो रुद्रैश्च रुद्राश्च रुद्राख्य इति प्राप्तो विचित्रताम्। मायाध्वनि कृप्तासु शिवैः शिवाभिधः भेदः तत्र रुद्रैः रुद्राख्य इति विचित्रतां प्राप्तः। ये कदा तत्र स्मृतं भवता ये प्रलयादि निरूपणे रुद्राः तदनन्तरं रुद्रैः शतरुद्रियं भवति, तदुपरि भवति कूष्माण्डाः, तदुपरि एतेषां भुवनानि सन्ति। तो अत्र रुद्रैश्च रुद्राख्य इति विचित्रतां प्राप्तः। ततः प्रोद्यत्क्रियासार प्रोल्लासात् क्रमशः स्फुटं सर्वगोचरं मायेय श्रुतवैखरी उपाश्रिता। तदनन्तरं ये मायीय यत् श्रुतवैखरी उपाश्रिताः वर्णवाक्य तदनन्तरं मायायाः अधस्तात् अध्वनि वैखरी भवति। तस्मिन् वैखरीम् उपाश्रित्य वैखरीम् उपाश्रिताः लोकगोचराः शास्त्रार्थाः भवन्ति वर्णवाक्यपदात्मानः। समाश्रित्य प्रवर्तन्ते तांस्तांस्तन्त्रावतारकान्। तदनन्तरं तन्त्राणाम् अवतारः यद्भवति गुरुशिष्य यत् किमपि वैखर्याम् उक्ति प्रत्युक्ति तारतम्येन यत् किमपि भवति तत्सर्वं मायाध्वनि मायायाः अधोधः मायाया अधः भवति। ततः प्रोद्यत्क्रियासार प्रोल्लासात् क्रमशः स्फुटं सर्वगोचरं मायेय श्रुतवैखरी उपाश्रिताः
वर्णपा वाक्यपदात्मानः शास्त्रार्थाः लोकगोचराः समाश्रित्य प्रवर्तन्ते तांस्तान् तन्त्रावतारकान् तेन प्रथमतो यावान् मायेयां वैखरीं दरीम्। अत्र दरी इति गुहा इत्यस्य वर्णनम् इति अर्थः भविष्यति। भवतां पार्श्वे मूलमात्रं PDF वर्तते, अनुवादः वा? मूलमात्रं। मूलमात्रं। सर्वगोचरमायीय श्रुतवैखरी उपाश्रिता वर्णवाद्यपदात्मानः शास्त्रार्थाः लोकगोचरा समाश्रित्य प्रवर्तन्ते। वर्णवाक्यपदात्मानः लोकगोचराः शास्त्रार्थाः एतान् वैखरी उपाश्रिताः सन्ति। वैखरीं समाश्रित्य प्रवर्तन्ते तासां संत्रावतारकान् तेन प्रथमतो यावान् मायीयां वैखरीं दरीम्। वैखरी दरी वैखर्याः निर्गमस्थानं भवति माया, मायीयं भवति। मायीयवर्णसंदृब्धं शास्त्रार्थो नायमागतः अन्तःसारविधोधैक परवाङ्गमयवर्णकः अकृत्रिमपरावेश मूलसंस्कारसंस्कृतः शास्त्रार्थो लौकिकान्तोऽस्ति सप्तत्रिंशे परे विभौ। तो ये सप्त परे विभौ ये शास्त्रार्थः लौकिकान्तः शास्त्रार्थः अकृत्रिम परावेश मूल संस्कार संस्कृतः शास्त्रार्थः लौकिकान्तः सप्तत्रिंशे परे सप्तत्रिंशति त्रिंश परे इति पाठः समीचीनं प्रतीयते। यतो हि माया भवति माया कतमः 30तमः त्रिंशत् परे 30 इति पाठः समीचीनं प्रतीयते। तो तावत् लौकिकान्तः शास्त्रार्थः मायीय वैखरी दरम् इति यत् प्रोक्तं वैखरीं दरीं यावत् भवति तावत् लौकिकः शास्त्रार्थः भवति। तत्र सतां हि भावानां क्वापि नास्त्येव सत्यता। तत्र केवलं शास्त्रमात्रम् एव भवति, शब्दमात्रं भवति, तत्र किमपि। यतो हि वैखर्यां शब्दस्य अर्थेन एकान्ततः पार्थक्यं विद्यते। तत्र असतां हि भावानां क्वापि नास्त्येव सत्यता स्वामिन्यभिनयाक्रान्त प्रकृतौ विनयः कुतः। तत्र भावानां सत्यता कथं नास्ति? स्वामिनी अभिनयाक्रान्त प्रकृतौ ये प्रकृत्या स्वामिनी अभिनयाक्रान्तः उद्धता धृष्टा वा सन्ति ये किं वर्तते न खलु ननु धृष्टा मुखरता। ये स्वामिनी परमेश्वरी गुरुषु वा ये अभिनयेन आक्रांत प्रकृतिः तेषां विनयः कुतः न कुतोऽपि इत्यर्थः। तस्मात् समस्त शास्त्रार्थ परतत्वात्मना स्थितः अतो वेदादयोप्येते मायया शासनांशवः। यथा शाङ्कराद्वैते अविद्यावद् विषयत्वात् शास्त्राणाम् इति प्रतिज्ञापितं तद्वत् इहापि आगमिकानां प्रसङ्गेऽपि वेदादयः अपि एते मायीया शासनांशवः। मायीय शासनस्य अंशमात्राणि सन्ति वेदादयः। ये अस्य आशयः भवता अधिगतं न वा? तस्मात् एतावता यत् प्रोक्तं तत्र सतां हि भावानां क्वापि नास्त्येव सत्यता तत्र नाम वैखर्यां। तस्मात् समस्त शास्त्रार्थः परतत्वात्मना स्थितः। ये परतत्वात्मना समस्त शास्त्रार्थः स्थितः शास्त्रस्य ये शास्त्रात् अस्मिन् अद्य तृतीये अध्येष्यामः शास्त्रीयोनित्वादि स्फुरन्ति भैरवादीत्य अप्रभावादेव नान्यथा न हि संविद विमर्शात् स्याद् अन्यत् क्वाप्येव कारणम्। तो शास्त्राणि मायीयाः शासनांशवः वेदादयः अपि एते शास्त्राः कथं स्फुरन्ति भैरवात् इति अप्रभावादेव नान्यतः। अन्यत् सर्वाणि शास्त्राणि भैरवादेव स्फुरन्ति अहमर्थात् एव स्फुरन्ति। यथा वैदिकेषु प्रणवो वेदः प्रणवः सर्ववेदानां सारतत्त्वप्रकाशकः। किं तस्य
समाधानं मुमुक्षूणां विधीयते यद्वा प्रणवो वेदः इत्यपि शास्त्रेषु लिखितं। प्रणवः वेदः मन्यते तद्वत् अहमर्थः आगमिकानां मते अहमर्थः अर्थात् भैरवमन्त्रः भैरवात् एव शास्त्रादीनां प्रभवः भवति इति आगमिकाः। संवित् नान्यस्य संवित् स्यात् संविदेव तथा यतः कार्यं च कारणं चेति तथात्व उपचर्यते परिणामे हि भावस्य क्रमाद् द्वितत धर्मणः आद्यन्तयोः संविदेव रूपत्वेन अवभासते। संविच्च कालकलनां सहेत यदि तत्स्फुटं भुञ्जीमहि निशातासि छिन्ना व्योमांश शर्गराः। अतः समग्रशास्त्राणि संवित् रूपा अपरिच्युते संविदः स्वप्रकाशत्वात् स्वप्रकाशानि वस्तुतः न च वाच्यं पृथक् जातु वाचकादि व्यवतिष्ठते स्वातन्त्र्याद् विधातैव भविष्य भाविवाच्यतया यतः कदाचित् वाचकांशस्तु स्वरूपग्रस्तवाचकः निर्भासते कदाचित् तु सामान्योल्लासवाचकः जातुचित् निकटानन्त विशेषण विशेषितः स्फुटस्वरूपवाच्यांश समुद्रैकेण भासते तेन अर्थपरता जातु स्वरूपपरता तथा बुभुत्सार्थ तथा बुभुत्सितार्थता वा क्वापि क्वचित् रसमयी दशा शब्दानां लक्ष्यते चित्रा संविद् रूपानपायतः संविद् विचित्रक कचनैः संविद् विचित्रक चनैः कच्यति इति किमद्भुतम्। इत्थं शिवात्मक विमर्श पदाद भिन्नः शब्दस्फुटत्वः इह स्वरप्रकाशः मानं तदेव चितिसार विमर्श मात्रम् अन्यत् पुनस्तदुपचारवशात् तथा हि। शास्त्राणां परभैरव मूलत्वम् एतावता साधितं। शास्त्राणि परभयमूलानि कथं यतो हि शास्त्राणि संविदात्मका संविधि व्यतिरिक्तं शास्त्रं नाम नास्ति किमपि। तो तदनन्तरं येषां त्रिप्रकारा स्थितिः शब्दस्य वाच्य वाचक और स्वातंत्र्य भाविवाच्यकता इत्यादि भेदेन यत् त्रिप्रकाराः अत्र स्थितिर्भवति तेष जातुचित् निकटानन्त विशेषण विशेष स्फुटस्वरूप वाच्यांश समुद्रेकेण अर्थपरता स्वरूपपरता बुभुत्सितार्थ अर्थपरता सुपार्थता बुभुत्सितार्थता और रसमयी दशा शब्दानां या लक्ष्यते तत् कथं भवति इति एतावता मीमांसितम्। अस्य विचारः श्वः करिष्यामः। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान्त्यश्च चतुष्कश्च नवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराज सहितं वन्दे गुरुर्मण्डलम्। अद्य त्रिपुरा रहस्यम् इत्यस्य चतुर्थोऽध्यायः पंचमः वा चतुर्थोऽध्यायः तात्पर्य दीपिकायां प्रथमोऽध्यायः। संवर्तकः दत्तात्रेय संवादः जातः। इदानीं दत्तात्रेय परशुराम संवादः चलति। तत्र कश्चित् तस्य नाम किम् आसीत् ये तत्र अस्य राज्ञः कश्चित् राजा आसीत्। सह्याचलवनं भीमं सिंहव्याघ्रादिसंकुलं महाबलो विविशतुर्धनुर्बाणधरौ किल। ये दो सेना हेमचूड़ः
हेमचूडः तत्र दशार्णाधिपतिः मुक्ताचूड इति नामधेय राजा आसीत्। तस्य कथा या अस्माभिः श्रुतम् अधीतं मुक्ताचूडराज्ञः कथा। तस्य कयाचित् तया तत्र व्याघ्रपादस्य पुत्र्यां राजा प्रसक्तः। तां दृष्ट्वा स राजपुत्रेण दृष्ट्वा राजपुत्रं कामेन विकृताकृतिं ज्ञात्वा योगदृशा सर्वं मत्वा युक्तं च तत्तदा दारक्रियार्थं तस्मै स हेमलेखां ददौ मुनिः। तस्मै हेमचूड इति नामधेयाय राज्ञै हेमलेखां दत्तवान्। तुष्टो राजकुमारोऽपि तामादाय पुरं ययौ मुक्ताचूडोऽति सन्तुष्टो महोत्सवविधानतः विवाहमकरोत् तस्य विधानेन क्षिति। अच्छा, मुक्ताचूडाय दत्तवान्। मुक्ताचूडः तस्य हेमचूडस्य सूनुः तस्मै दत्तवान्। अथ राजकुमारोऽपि तथा तया क्रीडापरः सदा सौदेषु इत्यादि तेन विहारादिकं करोति स्म। तत्र आगतं कण्ठलसंलग्नं चिरादपि विभाव्य च कदा नाथागतं चेति पृच्छस्य विदिता यथा चिरात् कण्ठं संलग्नम् अपि तदा आगतम् इति पृच्छति। तत्र ये अङ्कस्थितेऽपि दयिते किं कोऽयं प्रलापः पेशलेषु उपभोगेषु ये अपरापि अत्र उपनिषद् वर्तते। उपनिषदर्थः यदा जायया संपरिष्वक्तः न बाह्यं वेद न चान्तरः तस्य तद्वत् स मया विरहितां त्वां वै निमील्य नयने स्थितां यदा यदुपगच्छामि पश्यामि च तदा तदा विमुख्यां त्वयि भोगेषु विषयेषु सुखं मम कथं भवेत् दारुयूषा सङ्गतस्यैव तद्वद न तवाभिमतं त्यक्त्वा किञ्चित् मम समीहितं सर्वदा त्वाम् अनुगतो ज्योत्स्नां कुमुदवत् किल न च त्वाम् अननुगतोऽस्मीत्याह न तव इति न च त्वाम् अननुगतोऽस्मीत्याह न तव तदेवं ते कुतश्चित्तं ब्रूहि प्राणाधिकप्रिये येन शुद्धेत्तुमच्चित्तं शापितासि मया प्रिये एवं विषय विमुखम् इति त्रिपुरारहस्ये सत्सङ्गमहात्म्ये तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। पठ्यतां के.वी. कृष्णन् जी। प्रियस्य कण्ठासक्तस्य निशम्येवं वचो हि सा ईशस्मिताननाप्राह राजपुत्रमनिन्दिता अध्यायेमानमभितेऽस्मिन् आख्यायेन सुस्फुटं वैरस्यं भोगजालेषु वैराग्याय निरूप्यते। तत्र अध्याय अनिन्दिता इति न तस्याः विदितवेद्यायाः विषयवैमुख्यं मौढ्यादिना इति भावः। यदि राजय्य विदुषी आसीत् हेमलता तो अनिन्दिता बुबोधयिषिति राजपुत्रं युक्त्या ब्रवीदिदं राजपुत्र शृणु वचो नाहं त्वयि विरागिणी। बुबोधयिषिति येनं बोधयिष्यामीति इच्छायुता युक्तेति। बोधयिष्यामि इति इच्छायुक्ता विबोधयिष्यति। अग्रे किं स्यात् प्रियतमं लोके किं स्यात् प्रेतमं लोके किन्नु स्यात् अपर्यन्त्विति विचारपरमा नित्यं नान्तमेत्यत्र मे मतिः इति नासि विरागिणी तर्हि कुत एवमेति चेताः किं स्यादिति विचार एव परमो मुख्यध्येयो यस्याः अन्तं निश्चयम्। ध्यायाम्येतच्चिरा नित्यं स्त्रीस्वभाववशादहं नैतं जानामि तत्त्वं मे वक्तुमर्हसि तत्त्वतः। किमेतद्ध्यानेन ते फलमिति चेत् आह स्त्रीस्वभावेति तत्त्वमिति प्रियाप्रियस्वरूपस्य तत्त्वं याथार्थ्यम्। एवं प्रोक्तो हेमचूडप्रहस्य प्राहतां प्रियां नूनं स्त्रियो मूढधिय इति सत्यं न संशयः। प्रिया प्रिये हि जानन्ति पशुपक्षिसरीसृपाः
ततस्तेषां न दृश्यते हि प्रियेष्वप्रियकेषु च। कुतो मूढधिय इति चेदाह प्रियेति। यत् तिर्यञ्चोऽपि जानन्ति तत्र को अविचार इति भावः। प्रवृत्तिश्च निवृत्तिश्च किमत्र बहुचिन्तनं। सुखं यस्मात् तत्प्रियं स्यात् दुःखं यस्मात् तदप्रियं। कथं त्वयि एतत् पश्वादिज्ञानं विज्ञातम् इति चेदाह प्रवृत्तीति। प्रियाप्रिययोः प्रवृत्तिनिवृत्तिभ्याम् अनुमीयते इत्यर्थः। अत्र तिरश्चामपि प्रसिद्धेर्थम्। ननु तर्हि प्रियाप्रिययोः लक्षणं वदेति चेदाह सुखमिति। किमत्र मुक्तभावेन नित्यं चिन्तयसि प्रिये श्रुत्वा प्रियवचप्राह हेमलेखा पुनः प्रियम्। अत्र प्रसिद्धेर्थे सद्यं स्त्रियो मुग्धभावा नास्त्यासां सद्विमर्शनं तथाप्याहं बोधनीया त्वया सम्यक् विमर्शिना। सद्विमर्शनं सम्यक् विचारः। सुबोधिता त्वया चाहं चिन्तामेतां विसृज्यतु त्वया भोगेण सततं भवाम्यनुदिनं ततः। भोगेष्वासक्ता भवामि ततः बोधनानन्तरम्। राजन् सुखं च दुःखं च याभ्यां भवति ते ननु प्रियाप्रिये विनिर्देष्टे त्वया सूक्ष्मविमर्शिनः। तल्लक्षणं दूषयितुम् अनुवदति राजन् इत्यादि। एकमेव सुखं दुःखं कालदेशाकृतेर्भिदा जनयेदत्र तत्कस्मात् प्रतिष्ठाध्यवसायिनी। भिदा भेदेन एकमेव वस्तु कालादिभेदेन सुखं दुःखं च जनयेत्। अत्र एवं भूते वस्तुनि प्रतिष्ठा सुखसाधनमेव इति अव्यभिचारि प्रतिष्ठित स्वरूपता। अध्यवसायिनी निश्चयवती। यतो वन्य कालभेदात् पृथगेव फलप्रदः तथा देश विभेदेन अपि आकारस्य विभेदतः तदेव निरूपयति यत इति। पृथक् फलस्य सुखादेः प्रद एव। शीतकाले प्रियो वह्निरूष्मे त्वप्रिय एव हि हिमोष्णदेशभेदेन प्रियश्चाप्रियजेव च। एतदेव विविच्याः शीतेति। शीतप्रकृतिजीवानां प्रियोऽन्येषां तथेतरः। अथाप्यधिकभावेन अल्पभावेनैव मीमितः। प्रकृतिरूपाकार भेदेपि तथेत्याह शीतेति। वह्नेः अल्पानल्परूपाकार भेदेपि तथेत्याह अथेति। एवं सुखासुखयोः साधकत्वेन प्रियो प्रियश्च। एवं शीतं धनन्दाराः पुत्रा राज्यं तथेतरत्। अथाप्येवं महाराजो दारपुत्रधनैर्वृतः। उक्तमर्थम् अन्यत्र शोचति प्रसिद्धे अर्थे दुरूहानाम् एव श्लोकानां तात्पर्यदीपिनी टीका पठ्यते। शोचत्यनुदिनं कस्मान् न शोचन्तितरे कुतः योऽयं भोगः सुखार्थोऽति सोऽप्यनन्तो भवेन्ननु। न केनचित् तदखिलं प्राप्तं यस्मात् सुखं भवेत् यत् किञ्चित् लाभतो यत् स्यात् सुखं तत्रापि संशृणु। न तत् सुखं भवेन्नाथ यतो दुःखमिश्रितं। दुःखं तु द्विविधं प्रोक्तं बाह्यमान्तरमित्यपि। बाह्यं शरीरसम्भूतं धातुदोषादिसम्भवम् आन्तरं मानसं प्रोक्तं तच्च वाञ्छा समुद्भवम्। महत्तरं मानसं स्यात् येन ग्रस्तमिदं जगति वाञ्छैव दुःख विटपि बीजं सुदृढशक्तिकम्। यया किङ्करतां प्राप्ता कुर्वन्त्येव दिवानिशम् इन्द्रादयो विबुधा स्वर्निवासाः सदोदिताः। सुखं वाञ्छावशेषेऽपि यदस्य नृपसम्भव तद्दुःखमेव जानीहि यत्कृमिष्वपि सम्भवेत्। वरं कीटकृमिप्रभृतीनां सुखं तु यत् स्वल्पवाञ्छा सम्मिलितं नृणां किं स्यात् सुखं वद। वाञ्छाड समाविष्टो टकार अत्र टकार स्यात् मुद्रण यदि किञ्चिदुपेत्यतो सुखी भवेदिह तदा
को हि न स्यात् सुखी वद अखिलाङ्गे वह्निदग्धे सूक्ष्मपाटीरबिन्दुना यदि शीतलदेहः स्यात् तदा तदा सोऽपि सुखी भवेत्। सुखी भवेत्। यदि प्रियया शतशः वाञ्छाभिः समाविष्टः किञ्चिदुपैत्य यदि सुखी भवेत् तर्हि सर्वेपि सुखिनः किं न भवन्ति। यतो हि न भवन्ति तद्वत् अखिलाङ्गे यदि सम्पूर्णे शरीरे वह्निना शरीरं वह्निना दह्यते तो एक चन्दनबिन्दुना यदि शरीरे शीतलता स्यात् तर्हि शतशः वाञ्छाशतसमाविष्टः किञ्चित् प्राप्त्वा सुखी भवेत्। यतो हि तादृशः सुखं न प्राप्नोति तद्वत् यतापि दुःखेन यदि सुखं संभिन्नं स्यात् तत्तु दुःखमेव तावत्। प्रियाया संपरिष्वङ्गात् सुखं प्राप्नोति वै नरः। तत्रैवाङ्गस्य विस्पन्धात् दुःखं भवेन्ननु रत्यावेशात् परिश्रान्तिः सर्वेषां जायते किल अनन्तरं भारवाह पशोरिव परिश्रमः कथं पश्यैतः सौख्यं नाथै तन्मे समुच्यतां यावत् सुखं प्रियासङ्गे नाडी सङ्घट्टसम्भवम् तवास्ति तावन्न किमु शुनामस्तीह तद्वद यत्तत्तो ह्यतिरे गन्ते दृष्टसौन्दर्य रत्यावेशात् परिश्रान्तिः सर्वेषां जायते किल। रतेः या आवेशः कामवेगात् तत्र शान्तिर्भवति कामवेगस्य किन्तु तदनन्तरं भारवाह पशोरिव परिश्रमः। तदनन्तरं गार्हस्थ्यभरं वोढुं स पशुवत् स्थितः। कथं पश्यसि तत्सौख्यं नाथे तन्मे समुच्यतां यावत् सुखं प्रियासङ्गे नाडी सङ्घट्टसम्भवम् एवमस्य दुःखयुक्तत्वात् तत्तत् सौख्यं कथं पश्यसि। नाडी संघट्ट अच्छा तद केवलाभिमानोत्थम स्वाप्नस्त्री संगमे यथा पुरा कश्चित् राजसुतो मन्मथाधिकसुन्दरः काञ्चित् सुरूपिणीं प्राप्त स्त्रीं सर्वमनोहराम् अत्यन्तमनुरक्तः तस्यां राजकुमारकः सा त्वन्यस्मिन् राजसुता भृत्ये संसक्तमानसा सभृत्यो राजपुत्रं तं वञ्चयामास युक्तितः मदिरां मोहनार्थाय तस्मै दत्त्वातिमात्रकं ततो मदान्धाय चेटीं काञ्चित् प्रेष्य कुरूपिणीं बुभुजे तां तस्य पत्नीं सर्वलोकैकसुन्दरीम् एवमेव चिरं तत्र मदान्धो नृपतेः सुतः प्रत्यहं चेटिकां गच्छन् स्वात्मानं सममं सदा धन्योऽहमीदृशीं लोकसुन्दरीं प्रणप्रेयसीम् उपगच्छाम्यहं नित्यं न मे सदृशः क्वचित् एवं वृत्ते चिरे काले कदाचिद्दैव योगतः भृत्यो निधाय पानं स कार्ये चात्यन्तिकेयो अथ राजकुमारस्तत्पानं नात्यन्तिकं पपौ निमित्ततो ययो शीघ्रं प्रत्युत्सुकितमानसः शयनीयं मनस्कान्तं सर्वभोगत्वसंयुधं शचीघ्रं देवपतिरिव नन्दनसंस्थितं परार्थिपर्यङ्कगतां तां चेटीमुपसङ्गतः कामवेगेन वशो भुजेत्यन्तहरतः उपलभ्यादरत्यन्ते चेटीं तां विकृताकृतिं शङ्कितो मृडितश्चापि किमेतत् चिन्तयन् वसामप्रियतमेत्येवं तामन्वपृच्छद। पृष्ट्वैवं तेन सा चेटी विमदं तं निशामय निशाम्य तु वीदान किञ्चित् तं प्राह वेपमाना तदा ततः राजपुत्रोऽपि वैषम्यं चात्मवञ्चनं वामेन जग्राह कचे चेटीं क्रोधारुणे क्षणः कृपाणिमाददे दक्षहस्तेन नृपसंभवः तर्जयन्स्तां प्रत्युवाच वदवृत्तं यथा तथं नो चेन्न स्याज्जीवितं ते क्षणमात्रमपि द्रुतं समसैवं निशम्य तद्वाक्यं भीता प्राणपरीप्सया जगौ यथावत् तत्सर्वं चिराद्वृत्तं समास्थितं प्रादर्शयच्चापि तस्मै तां भृत्येन सुसङ्गतां क्वचित् भूमौ कटे भृत्यं कृष्णं पिङ्गळलोचनं प्रांशुं मलिनसर्वाङ्गं रोक्षवक्त्रं जुगुप्सितं समाश्लिष्टश्रान्तां सर्वाङ्गैः प्रेमभावतः मृदुबाहुलता वृत्तग्रीवस्य वदने स्वकं
निवेश्य वक्त्रकमलं पद्भ्यामाश्लिष्य गाढतः तस्योर्युग्मं तद्धस्तसंसक्तगुरुसुस्तनीं वासन्तिका विवलतामृतां कुसुमकोरकैः रोहिणीं राहुणोपेतां युवा पश्यन् नृपात्मजः एवं विधां समालोक्य निद्रयापगतस्मृतिं मोमुह्यमानश्चात्यन्तं क्षणं पश्चात्तिं भजन् यत्प्राहराजतनयस्तत्तं मत्तश्च राजतनयः तन्मत्तः श्रूयतां ननु धिग्मां नार्यमत्यन्तं मूढं मनोइदं धिगिये स्त्रीष्वपि सम्प्रीता धिगताश्च पुरुषाधमान् न कामिन्यः कस्यचित् सुरवृक्षस्यैव च शारिकाः। तस्य वैराग्यं मधुपन्नं ये वैराग्य शतके भी वर्तते धिगतां च तं च मदनं च इमां च मां च यां चिन्तयामि सततं मयि सा विरक्ता सोऽप्यन्नमिच्छति नरं स नरोऽन्यशक्तः अस्मत्कृते च परितुष्यति कश्चिदन्यं धिक्तां च तं च मदनं च इमां च मां च। तो स राजपुत्रस्य आख्यायिका अत्र प्रसक्तानुप्रसक्तिकया सम्प्राप्ता। ये हेमलता स्वभरतारं कं तस्य नाम किम् आसीत्? मुक्ताचूडं। मुक्ताचूडस्य सूनु पुत्राय तस्य हेमलता तस्मै सम्पूर्णं वृत्तान्तं श्रावयति। यत् सुखेन यथापि दुःखेन सम्भिन्नं यत् सुखं भवति तत् सुखमेव नास्ति, तच्चापाततः दुःखमेव। अच्छा, ओम नमः प्रणोम अस्य जातं मातश्री त्रिपुरे परात्परतरे देवी त्रिलोकी महासौन्दर्यार्णवमन्थनोद्भव सुधा प्राचुर्य वर्णोज्ज्वलाम् उद्यद्भानुसहस्र नूतन जपा पुष्पप्रभं ते वपुः स्वान्ते मे स्फुरतु त्रिकोणनिलयं ज्योतिर्मयं वाङ्मयम्। ओम नमो अहमर्धाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय गुरवे सच्चिदानन्दरूपाय शिवाय परमात्मने। इदानीं द्वितीयं सूत्रं चलति श्रीकण्ठभाष्यस्य पंचदश फलानि यावत् एनमव्यध्यस्यामः। तद् लक्षणाविधायकं द्वितीयाधिकरणम् अवतारयति भगवान् सूत्रकारः जन्माद्यस्य यतः। ज्ञाते लक्षणे वैयर्थ्यं, यदि लक्षणं ज्ञातं तर्हि वैयर्थं, तर्हि जिज्ञासा किमर्थं स्यात्? अज्ञातेऽपि लक्षणवैयर्थ्यात् अज्ञाते तदाकाङ्क्षानुपपत्ते। यदि न ज्ञातं तो यदि तस्य विषये किमपि न ज्ञातं, आकाङ्क्षा किमाकाङ्क्षा इति आकाङ्क्षा किमाकाङ्क्षा इति न सिद्ध्यति, तदा आकाङ्क्षानुपपत्तेः कथमत्र ब्रह्मणो लक्षणकथनप्रसङ्गः इति यदि भवदीयः वादिनः शङ्का चेतिति न शङ्कनीयम्। अध्ययनाद् आपाततो ज्ञाते ब्रह्मणि तद्योगात् लक्षणयोगात् लक्षणस्य योगः अध्ययनाद् आपाततः यत् ब्रह्म ज्ञातं परोक्षतया तस्मिन् एतेषां तस्मिन् लक्षणस्य योगः भवति। द्विविधो लक्षणदोषः। लक्षणदोषः द्विप्रकारः, लक्षणसामान्य और तत्तद्लक्षणविशेषदोषः। लक्षणसामान्ये तद्दोषनिराकरणेन लब्धोन्मेषे विशिष्य ब्रह्मलक्षणम् उदाहृत्य तस्य दुष्टत्वचिन्तनम् अवकाशं लभत इत्यभिप्रेत्य लक्षणसामान्यदोषं तावन्निराकर्तुम् उद्भावयति। सर्वादौ लक्षणसामान्यदोषं निराक्रियते ज्ञात इत्यादिना। लक्ष्यज्ञानार्थो न लक्षणप्रश्नः, येन ज्ञाते लक्ष्ये लक्षणवैयर्थम् अज्ञाते प्रश्नमूल तद्बुभुत्सानुपपत्तिः स्यात्, किन्तु लक्षणज्ञानार्थम्। अत्र लक्ष्यज्ञानार्थो न लक्षणप्रश्नः, लक्ष्यज्ञानार्थः। तत्र लक्ष्यज्ञानार्थः लक्षणप्रश्नः नास्ति। अस्मिन् जन्माद्यस्य
लक्षण द्वितीयाधिकरणम् अवतारयति लक्षणाविधायक लक्षण यत् पूर्वसूत्रस्य अन्तिमे किमस्ति उद्दिष्टस्य ब्रह्मणः निश्चायकं तल्लक्षणम् तल्लक्षणं ब्रह्मण उद्दिष्टस्य ब्रह्मणः निश्चायकम् तो लक्ष्य ज्ञानार्थो न लक्षण प्रश्नः न लक्षण प्रश्नः येन ज्ञाते लक्ष्ये लक्षणवैयर्थम् अज्ञाते प्रश्नमूल मूल मूल तद्बोधसानुपपत्ति स्यात् किंतु लक्षणज्ञानार्थः ये लक्षण प्रश्नः लक्षणज्ञानार्थः भवति न हि व्याप्त्याकांक्षादिलक्षण प्रश्नः तत्स्वरूप ज्ञानार्थ इति वक्तुं शक्यम् व्याप्ति आकांक्षादिलक्षण प्रश्नः तत्स्वरूप ज्ञानार्थं भवति इति वक्तुं न शक्यते न शोभनम् अतः प्राग व्याप्त्याकांक्षादि परिज्ञानाभावे बालांगनादि साधारणस्य धूमात् वन्यनुमानस्य शब्दार्थ प्रत्ययस्य च असंभव प्रसंगात् ततः प्राग्व्याप्त्याकांक्षादि परिज्ञानाभावे व्याप्त्याकांक्षादि परिज्ञानात् प्राक् तस्य पूर्वं यत् बालांगनादि साधारणस्य धूमाद् वन्यनुमानस्य शब्दार्थ प्रत्ययस्य च असंभव प्रसंगात् अत्र एतेषां ये शब्दार्थ प्रत्यय धूमाद् वन्यनुमानः बालांगनादि साधारणं तत् किं भवति येषाम् असंभव प्रसंगः आपतति तस्मात् लोके कश्चन्द्र इत्यादि प्रश्नः किं लक्षणश्चन्द्र इत्येवम् आदिरूपेण लक्षणविषयः अत्र लक्ष्यविषयः लक्षणज्ञानविषयः वा अविधायकत्वं सूत्रस्य इति मीमांसे प्रकटप्रकाशचन्द्र इत्यादि उत्तरम् अपि लक्षणज्ञापनार्थं न तु लक्षणमुखेन लक्ष्यज्ञापनार्थम् अस्य उदाहरणं दीयते किं लक्षणश्चन्द्रः अत्र लक्षणविषयः न तु लक्ष्यविषयः प्रकृष्टप्रकाशश्चन्द्रः इत्यादि उत्तरं यदि कश्चित् एवं उत्तरं दद्यात् प्रकृष्टप्रकाशश्चन्द्रः तो तत्र लक्षणज्ञापनार्थं न तु लक्षणमुखेन लक्ष्यज्ञापनार्थं प्रकृष्टप्रकाशत्वादि लक्षणज्ञापनार्थं तत् उत्तरं भविष्यति लक्षणमुखेन लक्ष्यज्ञापनार्थं न अतैव इत्याशङ्कायाम् अपि उक्तमेव आपत्तेः दूषणम् आवर्धनीयम् उक्तं यद् भवतां ये ज्ञाते सति अपि और अज्ञाते सति अपि तत्र किं भवति आकांक्षा लक्षणवैयर्थात् अज्ञातेपि और ज्ञातेपि तदाकांक्षायाः अनुपपत्तेः इति दूषणम् उभयथा तस्यैव आवृत्तिः इह अपि भवति ज्ञाते लक्षणे लक्षणोक्तिवैयर्थ्यात् अज्ञाते तदाकांक्षा अनुपपत्तेरिति उक्तं लक्षणं किम् उक्तमेव अवगमे दूषणम् आवर्धनीयम् कथमत्र ब्रह्मणो लक्षणकथन प्रसंग अत्र ब्रह्मणः लक्षणकथन प्रसंगः कथम् इति न शङ्कनीयम् लक्षणसामान्ये लब्धोन्मेषे विशिष्य कस्यचित् लक्षणप्रस्तावो युज्यते नान्यथा इति भावः लक्षणसामान्ये लब्धोन्मेषे विशिष्य कस्यचित् लक्षणप्रस्तावो युज्यते कस्यचित् न युज्यते लक्षणप्रस्तावः आपाततः ज्ञातस्य लक्षणस्य निश्चयो लक्षणस्य प्रयोजनम् इति न तद्वैयर्थ्यम् ज्ञातस्य लक्ष्यस्य यदि लक्ष्यस्य निश्चयः निश्चायकलक्षणः पुरा प्रोक्तं निश्चायक भाष्ये किं प्रोक्तं न अस्य भाष्ये गत अस्य सम्बन्धभाष्ये निश्चायक ब्रह्मणो निश्चायकं तल्लक्षणं किं ब्रह्मणः
निश्चायकम् अतएव प्रोक्तं निश्चायकम् यदि ब्रह्मणः लक्षणं किम् इति आकांक्षा मात्रं स्यात् चेत् तर्हि लक्ष्ये लक्ष्यज्ञापनार्थं भवति तर्हि तु लक्ष्ये आकांक्षा भविष्यति लक्ष्ये लक्ष्यज्ञानार्थम् एतत् स्यात् किन्तु अत्र लक्षणस्य कीदृशं लक्षणं निश्चायकं लक्षणं निश्चायकं लक्षणं तत् आपाततो ज्ञातस्य लक्ष्यस्य निश्चयो लक्षणस्य प्रयोजनम् इति न तद्वैयर्थ्यम् आपाततः ज्ञातस्य न हि लक्ष्यबुभुत्सानुपपत्तिरिति शङ्कितस्य लक्षणसामान्यदोषस्य परिहारं सूचयन् प्रकृतलक्ष्ये ब्रह्मणि आपातज्ञानम् उपपादयति नापि लक्ष्यबुभुत्सानुपपत्ति अत्र लक्ष्यबुभुत्सायाः लक्ष्यविषयकं यत् जिज्ञासा भवति तस्यापि अनुपपत्तिः अत्र नास्ति इति शङ्कितस्य एवं यस्य शङ्का स्यात् तत् लक्षणसामान्यदोषस्य परिहारं सूचयन् प्रकृतलक्ष्ये ब्रह्मणि आपातज्ञानम् उपपादयति अध्ययनात् तत् यत् अत्र प्रोक्तं निश्चायकं यद् लक्षणं लक्ष्यस्य निश्चयो लक्षणस्य निश्चायकलक्षणं कुतस्मात् अधिगतं नहीं निश्चायकलक्षणं तु वक्ष्यति अग्रे वक्ष्यति तो यस्य लक्षणम् अध्ययन आपाततः यद् ज्ञातं तद्भवति तस्यैव लक्षणस्य निश्चायकत्वं तल्लक्षणाविधायकं भवति द्वितीयाधिकरणम् नापि लक्ष्यबुभुत्सानुपपत्तिरिति जातम् अध्ययनादिति अयमाशयः ये ग्रन्थः वर्तते भवतां अत्र अध्यायनादापततो इति अध्यायन इति स्थाने अध्ययनम् इति क्रियते लघु क्रियते अस्माभिः काचित् अशुद्धिः प्रसक्ता अयमाशयः लक्षणेन लक्ष्यज्ञानमेव सर्वत्र लक्षणकथनस्य मुख्यं प्रयोजनम् लक्षणेन लक्ष्यज्ञानम् एव सर्वत्र लक्षणकथनस्य मुख्यं प्रयोजनम् किं भवति न्याये लक्षणावच्छेदकमन्तरेण लक्ष्यत्वानुपपत्तेः नहीं लक्ष्यत्वावच्छेदकत्वमन्तरेण लक्षणायाः अनुपपत्तेः लक्षणेन लक्ष्यज्ञानमेव सर्वत्र लक्षणकथनस्य मुख्यं प्रयोजनम् लक्षणज्ञानं तु तदुपयोगितया लक्ष्यते ज्ञाप्यते अनेन इति कारणार्थ ल्युडन्तस्य लक्षणशब्दस्य अत्र ल्युट् भवति ल्युट् लक्षणशब्दस्य ज्ञापक एव प्रसिद्धिप्राचुर्यात् ज्ञाप्ये तथा प्रसिद्ध्यभावात् तो लक्षणशब्द ज्ञापक एव भवति ज्ञाप्यः नहीं लक्ष्यः भवति ज्ञाप्यः लक्षणं नहीं अनुरलक्षणे लक्षण इत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इत्थं भूतलक्षणे इत्यादि अभियुक्तव्यवहारेषु हि ज्ञापक एव लक्षणशब्दः प्रसिद्धतरः यद्यपि क्वचित् अत्र ज्ञापकः वैकल्पिकेन क्वचित् ज्ञाप्यः अपि लक्षणस्य शब्दः भवति लक्षणस्य तत्र लक्षणावच्छेदन लक्ष्यत्वानुपपत्ते इति केचन लक्ष्यत्वलक्षणायाः यदि न्यायेन किन्तु प्रायशः प्रसिद्धतरो अर्थः लक्षणशब्दस्य ज्ञापक एव ननु आपातज्ञानस्यापि धर्मिणी निश्चयरूपत्वात् न तत्र स्वरूपेण निश्चयो लक्षणेन कर्तव्यः आपातज्ञानम् अध्ययनादिना यद् ज्ञानं प्राप्यते तद् पुरा तर्हि एव पुरा प्रोक्तम् अत्र किं स्वाध्यायानन्तर्यं स्वाध्यायो ध्येतव्यः इति यावत्तु सामान्यम् अध्ययना आपाततो ज्ञाने आपाततः अध्ययनानन्तरम् आपातज्ञानस्यापि धर्मनिश्चयरूपत्वात् न तत्र स्वरूपेण निश्चयो लक्षणेन कर्तव्यः वादी कथयति आपातज्ञानस्यापि धर्मिणी निश्चयरूपत्वात् तत्र स्वरूपेण निश्चयः लक्षणे न कर्तव्यः रूपान्तरेण चेत्
यदि स्वरूपेण निश्चयः न कर्तव्यः स्वरूपेण लक्षणेन, तो रूपान्तरेण चेत् तत् किं रूपान्तरम् इति चेत्, यदि रूपान्तरेण रूपान्तरेण यत् निश्चयः क्रियते तत् रूपान्तरं किम् इति पृष्टे सति उत्तरं तत्र उच्यते, क्वचित् शब्दविशेषवाच्यत्वं, क्वचित् तत्तत् प्रवृत्तिनिमित्ता साधारणधर्मः असाधारणधर्मः, क्वचित् उभयं निर्धारणीयं। तत्र प्रकृष्टप्रकाशश्चन्द्र इति लक्षणेन चन्द्रे चन्द्रपदवाच्यत्वं निर्धारणीयम्। क्वचित् शब्दविशेषवाच्यत्वम्, अन्यत्र तत्प्रवृत्तिनिमित्तिसाधारणधर्मः, क्वचित् शब्दविशेषवाच्यत्वम् और तत्प्रवृत्तिनिवृत्तिसाधारणधर्मश्च उभयोः तत् निर्धारणीयत्वं भवति। तत्र प्रकृष्टप्रकाशश्चन्द्र इति लक्षणेन चन्द्रे चन्द्रपदवाच्यत्वं निर्धारणीयम्। एकस्मिन् उदाहरणे प्रकाश प्रकृष्ट किं चन्द्र लक्षणस्य किम् आसीत्, चन्द्रमसः प्रकृष्टप्रकाशश्चन्द्र, प्रकृष्टप्रकाशश्चन्द्र इति लक्षणेन चन्द्रे चन्द्रपदवाच्यत्वं निर्धारणीयं। तथा हि वियति ज्योतिर्मण्डलम् उदीक्षमाणस्य अस्ति कश्चित् चन्द्रप्रातिपदिकस्य अर्थः। वियति ज्योतिर्मण्डलम् उदीक्षमाणस्य अस्ति कश्चित् चन्द्रप्रातिपदिकस्य अर्थः। स च अस्मिन् ज्योतिर्मण्डले वर्तते इति तावद् अवगतवतो अस्मिन् ज्योतिर्मण्डले कश्चन्द्र इति पृष्टवतः तदभिज्ञोपदिष्टेन लक्षणवाक्येन चन्द्रस्वरूपं वा तत्र चन्द्रत्वं वा न ज्ञापनीयम्। नक्षत्रादिस्वरूपवत् चन्द्रस्वरूपस्य समान वित्तिवेद्यायाः प्रकाशसंस्थानविशेषाभिव्यङ्ग्यायाः चन्द्रत्वजातेश्च प्रत्यक्षत्वात्। स्पष्टं भवति। यद्यपि चन्द्रे चन्द्रशब्दोल्लेखी चन्द्रत्वे चन्द्रत्वशब्दोल्लेखी वा प्रत्ययो न जायते, तयोः शक्तिग्रहाधीनत्वात् तयोः चन्द्रशब्दस्य चन्द्रत्वे चन्द्रशब्दस्य और चन्द्रशब्दोल्लेखी चन्द्रत्वे उभयोः शक्तिग्रहाधीनत्वात् तथापि वस्तुतश्चन्द्रत्वशब्दवाच्ययोर्व्यक्तिजात्योरनिवार्यं प्रत्यक्षम्। चन्द्रत्वशब्दवाच्ययोर्व्यक्तिजात्ययोरनिवार्यं प्रत्यक्षम्। एवं चन्द्रस्य नक्षत्रादिभ्यो व्यावृत्तिरविप्रत्यक्ष एव। अतश्चन्द्राद् व्यावृत्तो अयमित्येवं रूपात् व्यावृत्तिधिः तदा न भवति। अचन्द्र अव्यावृत्तो अयम् इति व्यावृत्तिधिः तत्र न भवति, यस्याः प्रकृष्टप्रकाशविशेषचन्द्रवाच्यत्व ग्रहाधीनत्वात्। तो अस्मिन् या विप्रतिपत्तिः क्रियते तस्याः समाधानं श्वः अध्येष्यामः। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं पटुमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। प्रणम्यन्ते स्वामीजी, नारायण प्रणम्यन्ते। नारायण। अच्छा, नारायण।
प्रणम्यन्ते स्वामी जी। नारायण।